अथ दशकं 5 विराट् पुरुषोत्पत्ति। व्यक्ताव्यक्तमिदं किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयं नो मृत्युश्च तदामृतं च समभून्नाग्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यधा किल परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषां नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भव। एवं च द्विपरार्धकालविगता वीक्षां च सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवने भावाय माया स्वयं मायाद खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रबिबिम्बितो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधदाम् आसाद्य वैकारिको भूयस्तैजसताम् असाविधि भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कभाष्यश्विनो वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरगान् भूमन्मानसबुद्ध्यहङ्कृतिमिळच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणं विभो तव बलाद् सत्त्वां च एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामसं च पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योमसतः ससर्जितविभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोधजरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनाद आद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसाद ये ते भूतगणास्तथेन्द्रियगणा देवाश्च जाथा पृथङ् नोषे गुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशं श्रेष्ठाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समानिर्भन्दन्नकृताश्चतुर्दश जगद्रूपं विराडाह्वयं साहस्रै करपादमूर्धनिवहैः निःशेषजीवात्मको निर्बाधोऽसि मरुत्पुराधिप समां त्रायस्व सर्वामया
നാരായണാഖിലഗുരോ ഭഗവൻ നമസ്തേ ഗോവിന്ദ.